संकल्पित प्रकारेण सह कुटुंबोद्भवानां यजमानस्यदाः गोत्रोद्भवस्य नामधेयस्य नल्लकम्मडि गोत्रोद्भवस्य केतिरेड्डी वेंकटरामरेड्डी नामधेयस्य सुप्रिया नाम्न्याः जय सूर्य प्रताप रेड्डी नामधेयस्य कलावतम्म नाम्न्याः सह कुटुंबानां क्षेमस्थैर्य धैर्यवीर्य विजयामयाय आरोग्य ऐश्वर्याभिवृद्ध्यर्थं सर्वार्थकाम्य मोक्षाख्य चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं आध्यात्मिकानि आदिदैविकानि श्री चौडेश्वरी देवता दिव्यानुग्रह सिद्ध्यर्थं त्रयात्मिक संप्रोक्षण महाकर्मणि अष्टोत्तर शतनामावली पूजां जगरिष्ये। ओम चौडेश्वर्यै नमः, विकृत्यै नमः, ओम विद्याय नमः, सर्वभूतहितप्रदाय नमः, श्रद्धाय नमः, विभूत्यै नमः, सुरभ्यै नमः, परमात्मिकाय नमः, वाजये नमः, पद्मालयाय नमः, पद्माय नमः, सुजये नमः, स्वाहाय नमः, सुधाय नमः, सदाय नमः, धन्याय नमः, हिरण्मये नमः, लक्ष्मी नमः, नित्यपुष्पाय नमः, देवावर्ये नमः, आदित्ये नमः, देव्ये नमः, देवताय नमः, वसुधाय नमः, वसुधारण्ये नमः, कामदाय नमः, क्षेमदाय नमः, श्रीरुहाय नमः, अनुग्रहणाय नमः, पुरुषाय नमः, भरगाय नमः, हरिवल्लभाय नमः, अशोकाय नमः, अमृताय नमः, दीप्ताय नमः, लोकशोकविनाशिन्यै नमः, धर्मनिलयाय नमः, करुणाय नमः, लोकमात्रे नमः, पद्मप्रियाय नमः, पद्माक्षे नमः, पद्मसुन्दर्यै नमः, पद्मोद्भवाय नमः, पद्माय नमः, पद्मनाभप्रियाय नमः, रमाय नमः। ओम श्री चौडेश्वरी देवताभ्यो नमः। नानाविध फलपुष्पाणि समर्पयामि। ओम आग्रापयामि। ओम मूर्धानं दिवोरधिं पृथिवीजावेश्वानरमृताय जातमग्न्यो कविं सम्राजमदितं जनानावासन्नावात्र जनयन्त्वदेवा। ओम देवस्य जातवेदो वज्रं निर्गुरुमः वशोमस्य वक्ष्यमावहदेवनन्दति जोजजा सर्वमङ्गलमाङ्गल्ये दिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते। जय बोलो श्री चौडेश्वरी माता की जय। जय बोलो नंदवरम चौडेश्वरी माता की जय। ओम श्रियमेवावरुन्धे श्रीदेवादे पुनर्निवेद्याः हेमो वेदास्त्रस्य सीतो वादवामः हेममेवावरुन्धे। चित्ता नक्षत्रं भवति चित्रं वा एतत् कर्म यदस्य मेध समृद्ध्यैः नवो नवो भवति जायमानो नाग्नेत्रसामेते गृहे भागं देवेभ्यो विदधात्यायन्ति चन्द्रमास्तिरतिदीर्घमायुः। यो वेदाहं मनो वेदा अमृतेनाहृतां पुरी तस्मै ब्रह्मचार्य कीर्तिमुर्धां ददो। नवो नवो भवति जायमानोन्नाग्नेतुर्गजामेत्यग्रे भागं देवेभ्यो विदधात्यायन्ति चन्द्रमास्तिरतिदीर्घमायुः। शतमानं भवति शताय पुरुषस्य तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति। आयुरारोग्य ऐश्वर्य धनकनक राजकीयायाम् उत्तीर्णत विजयलक्ष्मी अनुग्रह प्रसाद परिपूर्णता सिद्धिरस्तु। शतमानं भवति शताय पुरुषस्य तेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति दीर्घमायुः।
మనోభీష్ట చౌడేశ్వరగ్రహ సిద్ధిరస్తు. జయ బోలో నందవరం చౌడేశ్వరి మాతకి, జయ బోలో పెద్దకోట్ల చౌడేశ్వరి మాతకి. సాఫ్ట్వేరా రియల్ ఎస్టేటా పడిపోయిందని లేపుతున్నావా? హీరో సార్ తీసుకోరా కొంచెం పక్కరారా పక్కరారా కొంచెం పక్కరానరా. బాగా వదలే ఆరోగ్యంతో బాగుందా? ఏమ్మా బాగున్నారా? సరేట్రా ఏం చదువుతున్నావా? బాగా చదువుతా. మీరు కొంచెం బాగున్నావా? బాగున్నావా? ఎప్పుడు వస్తే? నేను 6 రోజుల నుంచి ఇక్కడే ఉన్నాను. కార్లో చూస్తున్నా బయలుదేరినట్టు. ఏడా ఆడుండ్రే